श्री सीतारामचंद्राभ्याम नमः। श्रीमद्वाल्मीकि रामायणं बालकांडं 61तमः सर्गः। विश्वामित्रो महातेजाः प्रस्थितान् वीक्ष्यतान् ऋषीन् अब्रवीन्नरशार्दूल सर्वांस्तान् वनवासिनः। महाविघ्नः प्रवृत्तोऽयं दक्षिणामास्थितो दिशं दिशमन्यां प्रपत्स्यामः तत्र तप्स्यामहे तपः। पश्चिमायां विशालायां पुष्करेषु महात्मनः सुखं तपश्चरिष्यामः सुखं तद्धि तपोवनम्। एवमुक्त्वा महातेजाः पुष्करेषु महामुनिः तप उग्रं दुराधर्षं तेपे मूलफलाशनः। एतस्मिन्नेव काले तु अयोध्याधिपतिर्महान् अम्बरीष इति ख्यातो यष्टुं समुपचक्रमे। तस्य वै यजमानस्य पशुमिन्द्रो जहारः प्रणष्टे तु पशौ विप्रो राजानम् इदमब्रवीत्। पशुरभ्याहृतो राजन् प्रणष्टस्तव दुर्नयात् आरक्षितारं राजानं घ्नन्ति दोषा नरेश्वर। प्रायश्चित्तं महध्येतन्नरं वा पुरुषर्षभ आनयस्व पशुं शीघ्रं यावत् कर्म प्रवर्तते। उपाध्याय वचः श्रुत्वा स राजा पुरुषर्षभः अन्वियेष महाबुद्धिः पशुं गोभिः सहस्रशः। देशाञ्जनपदांस्तांस्तान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणो महीपतिः। सपुत्रसहितं तात सभार्यं रघुनन्दन भृगुतुङ्गे समासीनं ऋचिकं सन्ददर्शः। ताम् उवाच महातेजाः प्रणम्याभिप्रसाद्य च महर्षिं तपसा दीप्तं राजर्षिरमितप्रभः। पृष्ट्वा सर्वत्र कुशलं ऋचिकं तम् इदं वचः गवां शतसहस्रेण विक्रीणीषे सुतं यदि पशोरर्थे महाभाग कृतकृत्योऽस्मि भार्गव। सर्वे परिगता देशा यज्ञं न लभे पशुं दातुमर्हसि मूल्येन सुतमेकमितो मम। एवमुक्तो महातेजा ऋचिकस्त्वब्रवीद्वचः नाहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथञ्चन। ऋचिकस्य वचः श्रुत्वा तेषां माता महात्मनाम् उवाच नरशार्दूलम् अम्बरीषम् इदं वचः अविक्रेयं सुतं ज्येष्ठं भगवानाह भार्गवः। ममापि दयितं विद्धि कनिष्ठं शुनकं प्रभो तस्मात् कनीयसं पुत्रं न दास्ये तव पार्थिव। प्रायेण हि नरश्रेष्ठ ज्येष्ठाः पितृषु वल्लभाः
मातॄणां च कनीयांसः तस्माद्रक्षे कनीयसम् उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च शुनः शेपः स्वयं राम मध्यमो वाक्यमब्रवीत् पिता ज्येष्ठमविक्रेयं माता चाह कनीयसं विक्रेयं मध्यमं मन्ये राजपुत्र नयस्व माम् अथ राजा महाबाहो वाक्यान्ते ब्रह्मवादिनः हिरण्यस्य सुवर्णस्य कोटिभिरत्नराशिभिः गवां शतसहस्रेण शुनः शेपं नरेश्वरः गृहीत्वा परमप्रीतो जगाम रघुनन्दन अम्बरीषस्तु राजर्षि रथमारोप्य सत्वरः शुनः शेपं महातेजा जगामाशु महायशाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 61तमः सर्गः।